वायुपुराणम् पूर्वार्धम् सप्तपञ्चाशत्तमोऽध्यायः यज्ञवर्णनम् ऋषय ऊचुः चतुर्युगाणि यान्यासन् पूर्वं स्वायम्भुवेन्तरे तेषां निसर्गं तत्त्वञ्च श्रोतुमिच्छामि विस्तरात्। सुत उवाच पृथिव्याधिप्रसङ्गेन यन्मया प्रागुदाहृतम् तेषां चतुर्युगं ह्येतत् प्रवक्ष्यामि निबोधत। संख्ययेह प्रसंख्याय विस्ताराच्चैव सर्वशः युगञ्च युगभेदञ्च युगधर्मं तथैव च। युगसन्ध्यं शकञ्चैव युगसन्धानमेव च। षट्प्रकारयुगाख्यानां प्रवक्ष्यामिह तत्त्वतः। लौकिकेन प्रमाणेन विबुद्धोऽब्धस्तु मानुषः तेनाब्देन प्रसङ्ख्याय वक्ष्यामिह चतुर्युगम्। निमेषकालकाष्ठा च कलाश्चापि मुहूर्तकाः निमेषकालतुल्यं हि विद्यालग्वक्षरञ्चय। काष्ठानिमेषादशपञ्च चैव त्रिंशत् च काष्ठा घणयेत्कलास्ताः। त्रिंशत्कलाश्चैव भवेन्मुहूर्तास्तत्त्रिंशता रात्र्यहनिसमेते। अहोरात्रे विभजते सूर्यो मानुषदैविके तत्राह कर्मचेष्टायां रात्रिस्वप्नाय कल्प्यते। पित्रिये रात्र्यहणिमासः प्रविभागस्तयो पुनः कृष्णपक्षस्त्वहस्तेषां शुक्लस्वप्नाय शर्वरी। त्रिंशच्च मानुषमासाः पित्र्यो मासश्च सस्मृतः। शतानि त्रीणि मासानां षष्टया चाप्यधिकानि वै। पितृसंवत्सरो ह्येष मानुषेण विभाव्यते। मानुषेणैव मानेन वर्षाणां यच्चतं भवेत्। पितॄणां त्रीणि वर्षाणि सङ्ख्यातानि ह तानि वै। चत्वारश्चाधिका मासाः पित्रे चैवेह कीर्तिताः। लौकिके नैव मानेन अब्दो यो मानुष स्मृतः। एतद्दिव्यमहोरात्रं शास्त्रेऽस्मिन्निश्वयो मतः। दिव्ये रात्र्यहनि वर्षं प्रविभागस्तयो पुनः। अहस्तत्रोदगयनं रात्रिस्याद्दक्षिणायनम्। एते रात्र्यहनि दिव्ये प्रसङ्कयाते तयो पुनः। त्रिंशच्च तानि वर्षाणि दिव्यो मासस्तु सस्मृतः।
मानुषञ्च शतं विद्धि दिव्यमाशास्त्रयस्तु ते तश चैव तथा हानि दिव्यो हेश विधिस्मृतः त्रीणि पर्श शतान्येव षष्टिवर्षाणि यानि च दिव्यसंवत्सरो हेश मानुषेण प्रकीर्तितः त्रीणि वर्षसहस्राणि मानुषेण प्रमाणतः त्रिंशद्यानि तु वर्षाणि मतसप्तर्षिवत्सरः नवयानि सहस्राणि वर्षाणां मानुषाणि तु अन्यानि नवतिश्चैव क्रौञ्च संवत्सरस्मृतः षट्त्रिंशत्तु सहस्राणि वर्षाणां मानुषाणि तु वर्षाणां तुश्शतं ज्ञेयं दिव्यो हेशतिधि स्मृतः त्रीण्येव नियोतान्येव वर्षाणां मानुषाणि च षष्टिश्चैव सहस्राणि सङ्ख्यातानि तु सङ्ख्यया दिव्यवर्षसहस्रं तु प्राहुसङ्ख्याविदो जनाः इत्येवमृषिभिर्गीतं दिव्यया सङ्ख्ययान्वितम् दिव्येनैव प्रमाणेन युगसङ्ख्याप्रकल्पनम् चत्वारि भारते वर्षे युगानि कवयो विदुः पूर्वं कृतयुगं नाम ततस्त्रेता विधीयते द्वापरश्च कलिश्चैव युगान्येतानि कल्पयेत् चत्वार्याहुसहस्राणि वर्षाणां तु कृतं युगं तत्र चावच्छति सन्ध्या तत्र तावच्छति सन्ध्या सन्ध्यांशश्च तथाविदः इतरासु च सन्ध्यासु सन्ध्यांशेषु च वैतृषु एकपायेन वर्तन्ते सहस्राणि शतानि च त्रेता त्रीणि सहस्राणि सङ्ख्यैव परिकीर्त्यते तस्यास्तु त्रिशति सन्ध्या सन्ध्यांशश्च तथाविदः द्वापरं द्वे सहस्रे तु युगमाहुर्मणिषिणः तस्यापि द्विशति सन्ध्या सन्ध्यांश सन्ध्यया समः कलिं वर्षसहस्रं तु युगमाहुर्मणिषिणः तस्याप्येकशति सन्ध्या सन्ध्यया समः एषा द्वादशसहस्री युगाख्या परिकीर्तिता कृतं त्रेता द्वापरञ्च कलिश्चैव चतुष्टयम् अत्र संवत्सरा सृष्टा मानुषेण प्रमाणतः कृतस्य तावद्वक्ष्यामि वर्षाणां तत्प्रमाणतः सहस्राणां शतान्यत्र चतुर्दश तु सङ्ख्यया चत्वारिंशत् सहस्राणि कलिकालयुगस्य तु एवं सङ्ख्यातकालश्च कालेष्विह विशेषतः
एवं चतुर्युगकालो विना संज्ञां शकै स्मृतः चत्वारिंशत् त्रीणि चैव नियुक्तानि च संख्यया विंशतिश्च सहस्राणि ससंध्यांशश्चतुर्युगः एवं चतुर्युगाख्यातो साधिकाहेकसप्ततिः कृतत्रेतादियुक्ता सा मनोरन्तरमुच्यते मन्वन्तरस्य संख्यातो वर्षाग्रेण निबोधत त्रिंशत्कोट्यस्तु वर्षाणां मानुषेण प्रकीर्तिताः सप्तषष्टिस्तथान्यानि नियुतान्यधिकानि तु विंशतिश्च सहस्राणि कालोऽयं साधिकां विना मन्वन्तरस्य सङ्ख्यैषा सङ्ख्या विद्भिर्द्विजै स्मृता मन्वन्तरस्य कालोऽयं युगैः सार्धं प्रकीर्तितः चतुःसहस्रयुक्तं वै प्रथमं तत्कृतं युगम् त्रेतावशिष्टं वक्ष्यामि द्वापरं कलिमेव च युगपत्समवेतार्थो द्विधा वक्तुं न शक्यते क्रमागतं मया हेतत्तुभ्यं प्रोक्तं युगद्वयं ऋषिवंशप्रसङ्गेन व्याकुलत्वात् तथैव च तत्र त्रेतायुगस्यादौ मनुसप्तर्षयश्च ते श्रौतं समार्तं च धर्मं च ब्रह्मणा च प्रचोदितं दाराग्निहोत्र संयोगं मृग्यजुस्साम संहितम् इत्यादि लक्षणं श्रौतं धर्मं सप्तर्षयो ब्रुवन् परस्परागतं धर्मं स्मार्तं चाचारलक्षणं वर्णाश्रमाचारयुतं मनुस्वायम्भुवो ब्रवीत् सत्येन ब्रह्मचर्येण श्रुतेन तपसा च वै तेषां सुतप्ततपसाम् आर्षेयेन क्रमेण तु सप्तर्षीणामनोश्चैव आद्ये त्रेतायुगस्य तु अबुद्धिपूर्वकं तेषाम् अक्रियपूर्वमेव च अभिव्यक्तास्तु ते मन्त्रास्तारकात्यैर्निदर्शनैः आदिकल्पे तु देवानां प्रादुर्भूतास्तु ते स्वयम् प्रणाशे त्वत्सिद्धीनाम् अप्यासाञ्च प्रवर्तनम् आसन्मन्त्रव्यतीतेषु एकल्पेषु सहस्रशः ते मन्त्रा वै पुनस्तेषां प्रतिभाससमुत्थिताः रुचो यजुंषि सामानि मन्त्राश्चातर्वणानि च सप्तर्षिभिस्तु ते प्रोक्ताः स्मार्तं धर्मं मनुर्जगौ त्रेताधौ संहिता वैदाः केवल धर्मशेषतः संरोधादायोषश्चैव व्यस्यन्ते द्वापरेषु ते ऋषयस्तपसा देवाः कलौ च द्वापरेषु वै
अनादि निधनादिव्याः पूर्वं सृष्टा स्वयंभुवा सधर्मा स्वप्रजा सांगा यथा धर्मं युगे युगे विक्रीडन्ते समानार्था वेदवादा यथा युगम् आरम्भयज्ञा क्षत्रस्य अवीर्यज्ञाभिशाम्पतेः परिचारयज्ञा शूद्रास्तु जपयज्ञा द्विजोत्तमाः तथा प्रमोदिता वर्णास्त्रेतायां धर्मपालिताः क्रियावन्त प्रजावन्तः समृद्धा सुखिनस्तथा ब्राह्मणाननो वर्तन्ते क्षत्रिया क्षत्रियान्विषः वैश्यानो वर्तिन शूद्राः परस्परमनुव्रताः शुभा प्रवृत्तयस्तेषां धर्मावर्णाश्रमास्तथा संकल्पितेन मनसा वाचोक्तेन स्वसर्मणा त्रेतायुगे त्वविकलः कर्मारम्भ प्रसिद्ध्यति आयुर्मेधा बलं रूपं आरोग्यं धर्मशीलता सर्वसाधारणा हेते त्रेतायां वै भवन्त्युत वर्णाश्रम व्यवस्थानं तेषां ब्रह्मा तथा करोत् पुनः प्रजास्तुता मोहात्तान् धर्मान् ह्यपालयन् परस्पर विरोधेन मनुन्ता पुनरन्वयुः मनुस्वायम्भुवो दृष्ट्वा याता सत्यं प्रजापतिः धाता तु शतरूपायाः पुमान् स उदपादयत् प्रियव्रतोत्तानपादो प्रथमन्तो महीपति तत प्रभृति राजान उत्पन्ना दण्डधारिणः प्रजानां रञ्जनाच्चैव राजानस्वभवन् रुषाः प्रच्छन्न पापा ये जेतुम् अशक्या मनोजा भुवि धर्मसंस्थापनार्थाय तेषां शास्त्रे तपोमया वर्णानां प्रविभागाश्च त्रेतायां सम्प्रकृतिताः संहिताश्च ततो मन्त्रा ऋषभिर्ब्रह्मणे स्तुते यज्ञप्रवर्तितश्चैव तदा ह्येवन्तो दैवतैः यामै शुक्लैर्जपैश्चैव सर्वसंभारसंवृतैः सार्धं विश्वभुजा चैव देवेन्द्रेण महौजसा स्वायम्भुवेन्तरे देवैर्यज्ञास्ते प्रवर्तिताः सत्यं जपस्तपोदानं त्रेतायां धर्म उच्यते क्रियाधर्मश्च ह्रसते सत्यधर्म प्रवर्तये क्रियाधर्मश्च ह्रसते सत्यधर्म प्रवर्तते प्रजायन्ते ततः शूरा आयुष्मन्तो महाबलाः न्यस्तदण्डमहाभागा यज्वानो ब्रह्मवादिनः पद्मपत्रायताक्षाश्च पृतुरस्कासु संहिताः सिंहान्तका महासत्त्वा मत्तमातङ्गगामिनः महाधनोर्धराश्चैव त्रेतायां चक्रवर्तिनः
सर्वलक्षण सम्पन्नान्यग्रोध परिमण्डलाः न्यग्रोधौतौ स्मृतौ बाहो व्यामो न्यग्रोध उच्यते वामेनैवोच्छ्रयाद्यस्य समवूर्ध्वन्तो देहिनः समुच्छ्रयपरिणाहो ज्ञेयो न्यग्रोधमण्डलः चक्रम रतो मणिर्भार्या निधिरश्चागजस्तता सत्तातिशय रत्नानि सर्वेषां चक्रवर्तिनां चक्रम रतो मणि खड्गम् चक्रम रतो मणि कंगम धनुरत्नं च पंचमम् केतुर्निदिश्च सप्तैते प्राणहीना प्रकीर्तिताः भार्या पुरोहितश्चैव सेनानी रथकृच्छयः मन्त्र्यश्वकलभश्चैव प्राणिन सम्प्रकीर्तिताः रत्नान्येतानि दिव्यानि संसिद्धानि महात्मनां चतुर्दश विधेयानि सर्वेषां चक्रवर्तिनां विष्णोरंशेन जायन्ते पृथिव्यां चक्रवर्तिनः मन्वन्तरेषु सर्वेषु अतीतानागतेषु वै भूत भव्यानि यानिह वर्तमानानि यानि च त्रेतायुगादिकेष्वत्र जायन्ते चक्रवर्तिनः भद्राणि माणि तेषां वै भवन्तिह महीक्षिताम् अद्भुतानि च चत्वारि बलं धर्मसुखं धनम् अन्योन्यस्या विरोधेन प्राप्यन्ते वै नृपैः समम् अर्थो धर्मश्च कामश्च यशो विजय एव च ऐश्वर्येणाणि माद्येन प्रभुशक्त्या तथैव च अन्येन तपसा चैव ऋषेण भवन्ति च बलेन तपसा चैव देवदानवा मानुषान् लक्षणैश्चापि जायन्ते शरीरस्थैर्मानुषैः केशस्थिता ललाटोर्णा जिह्वा चास्य प्रमार्जनी ताम्रप्रभोष्टदन्तोष्ठाः श्रीवत्ताश्चोर्ध्वरोमशाः आजानुबाहनश्चैव जालहस्ता वृषाङ्किताः न्यग्रोधपरिणाश्च सिंहस्कन्धा सुमेहनाः गजेन्द्रगतयश्चैव महाहनव एव च पादयोश्चक्र मत्स्यौतो शङ्खपद्मौतो हस्तयोः पञ्चाशीतिसहस्राणि ते भवन्त्यजरानृपाः असङ्गागतयस्तेषां चतस्रश्चक्रवर्तिनाम् अन्तरिक्षे समुद्रे च पाताले पर्वतेषु च ये जदानं तपस्सत्यं त्रेतायां धर्म उच्यते तदा प्रवर्तते धर्मो वर्णाश्रम विभागशः मर्यादास्थापनार्थं च दण्डनीति प्रवर्तते हृष्टपुष्टा प्रजा सर्वा ह्यरोघा पूर्णमानसाः
एको वेदश्चतुष्पादस्त्रेतायुगविधो स्मृतः त्रीणि वर्षसहस्राणि तदा जीवन्ति मानवाः पुत्रपौत्रसमाकीर्णा म्रियन्ते च क्रमेण तु एष त्रेतायुगे धर्मस्त्रेतासन्धो निबोधत त्रेतायुगस्वभावस्तु सन्ध्यापादेन वर्तते सन्ध्यायां वै स्वभावस्तु युगपादेन तिष्ठति शांशपायन उवाच कथं त्रेतायुगमुखे यज्ञस्यासीत् प्रवर्तनम् पूर्वं स्वायं भुवे सर्गे यतावत् तद्ब्रवीहि मे अन्तर्हितायां सन्ध्यायां सार्धं कृतयुगेन वै कलाख्यायां प्रवृत्तायां प्राप्ते त्रेतायुगे तदा वर्णाश्रमव्यवस्थानं कृतवन्तश्च वै पुनः संभारांस्तांश्च संभृत्य कथं यत्र प्रवर्तितः एतच्छ्रुत्वा ब्रवीत्सुतः श्रूयतां शांशपायन यथा त्रेतायुगमुखे यज्ञस्यासीत् प्रवर्तनम् ओषधेषु च जातासु प्रवृत्ते वृष्टिसर्जने प्रतिष्ठितायां वार्तायां गृहाश्रमपुरेषु च वर्णाश्रमव्यवस्थानं कृत्वा मन्त्रांश्च संहिताम् मन्त्रान् संयोजयित्वा त इहामुत्रेषु कर्मसु तथा विश्वमुगीन्द्रस्य यज्ञं प्रावर्तयत्तदा दैवतैः सहितः सर्वैः सर्वसंभारसंभृतम् अथाश्वमेधे वितते समाजग्मोर्महर्षयः यजन्ते पशुभिर्मेध्यैर्हुत्वा सर्वे समागताः कर्मव्यग्रेषु ऋत्विक्षु सतते यज्ञकर्मणि सम्प्रगीतेषु तेष्वेवम् आगमेष्वत सत्वरम् परिक्रान्तेषु लघुषु अध्वर्यो वृषभेषु च आलब्धेषु च मेध्येषु तथा पशुगणेषु वै हविष्यग्नो हूयमाने देवानां देवहोत्रुभिः आहूतेषु च देवेषु यज्ञभाक्षो महात्मसु यैन्द्रियात्मका देवा यज्ञभाजस्तथा तु ये तान्यजन्ते तदा देवाः कल्पादिषु भवन्ति ये अध्वर्यव प्रैषकाले व्युत्थिता ये महर्षयः महर्षयस्तु तान् दृष्ट्वा दीनान् पशुगणान् स्थितान् पप्रचुरिन्द्रं सम्भूय कोऽयं यज्ञविधिस्त्वत् पप्रचुरिन्द्रं सम्भूय कोऽयं यज्ञविधिस्तव अधर्मो बलवानेश हिंसा धर्मिस्तया तव नेष्टपशुवदस्त्वेष तव यज्ञे सुरोत्तम अधर्मो धर्मगाताय प्रारब्ध पशुभिस्त्वया
नायं धर्मो ह्य धर्मो यम न हिंसा धर्म उच्यते आगमेन भवान् यज्ञं करोतु यदि इच्छसि विदे दृष्टेन यज्ञेन धर्ममव्यय हेतुना यज्ञबीजे सुरश्रेष्ठ येषु हिंसा न विद्यते त्रिवर्ष परमं कालं मुषितैरप्ररोहिभिः एष धर्मो महानिन्द्र स्वयंभो विङ्कितपुरा एवं विश्व भुगिन्द्रस्तो मुनिभिस्तत्त्वदर्शिभिः जंगमै स्थावरैर्वेति कैर्यष्टव्यमिहोच्यते ते तु खिन्ना विवादेन तत्त्वयुक्ता महर्षयः सन्धाय वाक्यमिन्द्रेण प्रपच्युश्चेश्वरं वसुं ऋषय ऊचुः महाप्राज्ञ कथं दृष्टस्त्वया यज्ञविधिर्नृप उत्तानपादे प्रब्रूहि संशयं चिन्दिन प्रभो श्रुत्वा वाक्यं ततस्तेषाम् अविचार्य बलबलं वेदशास्त्रमनुस्मृत्य यज्ञतत्त्वमुवाचः यतोपदिष्टैर्यष्टव्यम् इति होवाच पार्थिवः यष्टव्यं पशुभिर्मेध्यैरथबीजै फलैस्तथा हिंसा स्वभावो यज्ञस्य इति मे दर्शयत्यसौ यतेह संहिता मन्त्रा हिंसालिङ्गा महर्षिभिः दीर्घेन तपसा युक्तैर्दर्शनैस्तारकादिभिः तत्प्रमाण्यान्मया चोक्तं तस्मान् मामन्तुमर्हथ यदि प्रमाणं तान्येव मन्त्रवाक्यानि वैद्विजाः तदा प्रावर्तया यज्ञो ह्यन्यता नोनृतं वचः एवं हृतोत्तरास्ते वै युक्तात्मानस्तपोधनाः तदस्वभवनं दृष्ट्वा समर्थं वाग्यतो भव नित्यावादी नृपो यस्मात् प्रविवेशरसतलम् इत्युक्तमात्रे नृपतिः प्रविवेशरसतलम् ऊर्ध्वचारी वसुर्भूत्वा रसातलचरो भवत् वसुधातलवासितो तेन वाक्येन सोऽभवत् धर्माणां संशयश्चेता राजा वसुरथागतः तस्मान्न वाच्यमेकेन बहुज्ञेनापि संशयः बहुधारस्य धर्मस्य सूक्ष्माद्दूरमुपागतिः तस्मान्न निश्चयाद्वक्तुं धर्मशक्यस्तु केनचित् देवानृषेनुपादाय स्वायम्भुवमृते मनुं तस्मान्नहिंसा धर्मस्य द्वारमुक्तं महर्षिभिः ऋषिकोटिसहस्राणि कर्मभिस्वैर्दिवं ययुः तस्मान्न दानं यज्ञं वा प्रशंसन्ति महर्षयः तुच्छं मूलं फलं शाकं मुदपात्रं तपोधनाः
एवं दत्वा विभवतः स्वर्गलोके प्रतिष्ठिताः अद्रोहश्चाप्यलोभश्च दमोभूत दया तपः ब्रह्मचर्यं तथा सत्यम् अनुक्रोश क्षमा धृतिः सनातनस्य धर्मस्य मूलमेतद् दुरासदम् धर्ममन्त्रात्मको यज्ञस्तपश्चानशनात्मकम् यज्ञेन देवानाप्नोति वैराग्यं तपसा पुनः ब्राह्मण्यं कर्म संन्यासात् वैराग्यात् प्रेक्षते लयम् ज्ञानात् प्राप्नोति कैवल्यं पञ्चैतागतय स्मृताः एवं विवाद सुमहान् यज्ञस्यासीत् प्रवर्तने ऋषीणां देवतानां च पूर्वं स्वायम्भुवेन्तरे ततस्ते ऋषयो दृष्ट्वाद्भुतं वत्म बलेन तु वसोर्वाक्यमनादृत्य जग्मुस्ते वै यथा गताः गतेषु देवसङ्ख्येषु देवायज्ञमवाप्नुयुः श्रूयन्ते हि तपःसिद्धा ब्रह्मक्षत्रमया नृपाः प्रियव्रतोत्तानपादो ध्रुवो मेधातिथिर्वसुः सुमेधा विरजाश्चैव शङ्खपाद्रज एव च प्राचीन बर्हि पर्जन्यो हविर्धानादयो नृपाः एते चान्ये च बहवो नृपा सिद्धा दिवं गताः राजर्षयो महासत्त्वा येषां कीर्ति प्रतिष्ठिता तस्मात् विशेष्यते यज्ञात् तपः सर्वेषु कारणैः ब्रह्मणा तपसा सृष्ट जगद्विश्वमिदं पुरा तस्मान्नात्येति तद्यज्ञं तपोमूलमिदं स्मृतम् यज्ञप्रवर्तनं हेव मतः स्वायम्भुवेन्तरे ततः प्रभृति यज्ञोऽयं युगैः सह व्यवर्तत इति श्रीमहापुराणे वायुप्रोक्ते यज्ञप्रवर्तनं नाम सप्तपञ्चाशत्तमोऽध्यायः।